ॐ अस्मद्गुरुभ्यो नमः। गते रामे प्रशान्तात्मा रामो दाशरथिर्धनुः वरुणाय अप्रमेयाय ददौ हस्ते ससायकम् अभिवाद्य ततो रामो वसिष्ठप्रमुखान् ऋषीन् पितरं विह्वलं दृष्ट्वा प्रोवाच रघुनन्दनः जामदग्न्यो गतो रामः प्रयातु चतुरङ्गिणी अयोध्याभिमुखी सेना त्वया नाथेन पालिता। रामस्य वचनं श्रुत्वा राजा दशरथः सुतं बाहुभ्यां सम्परिष्वज्य मूर्ध्नि चाघ्राय राघवम् गतो राम इति श्रुत्वा हृष्टः प्रमुदितो नृपः पुनर्जातं तदा मेने पुत्रमात्मानमेव च चोदयामास तां सेनां जगामासु ततः पुरीं पताकाध्वजिनीं रम्यां तूर्योद्घुष्टनिनादितां सिक्तराजपथां रम्यां प्रकीर्णकुसुमोत्करां राजप्रवेशसुमुखैः पौरैः मङ्गलवादिभिः सम्पूर्णां प्राविशद्राजा जनौघैः समलङ्कृतां पौरैः प्रत्युद्गतो दूरं द्विजैश्च पुरवासिभिः पुत्रैरनुगतः श्रीमान् श्रीमद्भिश्च महायशाः प्रविवेशगृहं राजा हिमवत्सदृशं पुनः ननन्दसजनो राजा गृहे कामैः सुपूजितः कौसल्या च सुमित्रा च कैकेयी च सुमध्यमा वधूप्रतिग्रहे युक्ता याश्चान्या राजयोषितः ततः सीतां महाभागाम् ऊर्मिळां च यशस्विनीं कुशध्वजसुते चोभे जगृहुः नृपपत्नयः मङ्गलालापनैश्चैव शोभिताः क्षौमवाससः देवतायतनान्यासु सर्वास्ताः प्रत्यपूजयन् अभिवाद्याभिवाद्यांश्च सर्वा राजसुतास्तदा रेमिरेमुदिताः सर्वा भर्तृभिः सहितारः कुमाराश्च महात्मानो वीर्येण अप्रतिमा भुवि कृतदाराः कृतास्त्राश्च सधनाः सुहृज्जनाः शुश्रूषमाणाः पितरं वर्तयन्ति नरर्षभाः कस्यचित् वधकालस्य राजा दशरथः सुतं भरतं कैकेयीपुत्रम् अब्रवीत् रघुनन्दनः अयं केकयराजस्य पुत्रो वसति पुत्रका त्वां नेतुम् आगतो वीरायुधाजिन्मातुलस्तव श्रुत्वा दशरथस्यैतद्भरतः कैकेयीसुतः गमनायाभिचक्राम शत्रुघ्नः सहितस्तदा आपृच्छ्य पितरं सूरो रामं च अक्लिष्टकारिणं मातृश्चापि नरश्रेष्ठाः शत्रुघ्नः सहितो ययौ गते तु भरते रामो लक्ष्मणश्च महाबलः पितरं देवसङ्काशं पूजयामास तुस्तदा पितुराज्ञां पुरस्कृत्य पौरकार्याणि सर्वशः चकार रामो धर्मात्मा प्रियाणि च हितानि च मातृभ्यो मातृकार्याणि कृत्वा परमयन्त्रितः गुरूणां गुरुकार्याणि काले कालेऽन्ववैक्षत एवं दशरथः प्रीतो ब्राह्मणानैगमास्तदा रामस्य शीलवृत्तेन सर्वे विषयवासिनः तेषाम् अतियशालोके रामः सत्यपराक्रमः
स्वयंभूरिव भूतानां बभूव गुणवत्तरः रामस्तु सीतया सार्धं विजहार बहून् ऋतून् मनस्वी तद्गतस्तस्या नित्यं हृदि समर्पितः प्रिया तु सीता रामस्य दाराः पितृकृता इति गुणाद्रूपगुणाच्चापि प्रीतिर्भूयोऽभ्यवर्धत तस्याश्च भर्ता द्विगुणं हृदये परिवर्तते अन्तर्जातम् अपि व्यक्तम् आख्याति हृदयं हृदा तस्य भूयो विशेषेण मैथिलीजनकात्मजा देवताभिः समारूपे सीता श्रीरिव रूपिणी तया स राजर्षिसुतोभिरामया समेयिवान् उत्तमराजकन्यया अतीव रामः सुशुभेति कामया विभुश्रिया विष्णुरिव अमरेश्वरः इति श्रीमद् रामायणे बालकाण्डे सप्तसप्ततिमः सर्गः. An important note, if you would like to learn the recitation of these slokas, you can refer to the PDFs given in the description below. Jai Shri Ram.